धर्मजमात गुरवे नमो नमः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्वस्तिभिः विषेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। श्री सद्गुरुमूर्तये नमः। ओम देवीं वाचमन्त्रयन्त देवास्तां विश्वरूपा वृषभो वदन्ति सा नो मन्त्रेशमूर्जन्दुहानां धेनुर्वागस्मानवसुष्टुतयतो यं मुहूर्तस्य मुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु रुद्ध्यास्मभ्येर्णोत्या मित्रं देवमित्रधेयं नोऽस्तु अनुराधानविषावर्धयन्तः शतं जीवेम शरदस्ववीराः उत्तरोत्तराभिवृद्धिरस्तु यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणात् पुंसां सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभव तेषामिन्दीवरस्यामो हृदयस्थो जनार्दनः। ओम पूर्वोक्तेवं विशेषण विशिष्टायाम् अस्यां सजमानस्य गोत्रोद्भवस्य शिवगोत्रोद्भवस्नामधेयस्य राधाकृष्णनामधेयस्य सह कुटुम्बस्य शिवगोत्रोद्भवस्नामधेयस्य शरणप्रकाश पटेल नामधेयस्य सह कुटुम्बस्य शिवगोत्रोद्भवस्नामधेयस्य चंद्रशेखर पटेल नामधेयस्य सह कुटुम्बस्य औडन्य गोत्रोद्भवस्नामधेयस्य जगदेव नामधेयस्य सह कुटुम्बस्य शिवगोत्रोद्भवस्य सिद्धलिंगारेड्डी नामधेयस्य सह कुटुम्बस्य सपुत्रकस्य सह कुटुम्बानां क्षेम स्थेम धैर्य स्थैर्य विजय वीर्य अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थं भक्ति ज्ञान वैराग्य योग्यता सिद्ध्यर्थं सूर्यादीनां नवानां ग्रहाणां अनुकूल्यता सिद्ध्यर्थं दिने दिने उद्योगादि व्यापारादि व्यवसायादि राजकीयादि अधिक लाभाभि वृद्ध्यर्थं श्री वीर धर्मजमात कृपा कटाक्ष संपूर्ण प्राप्त्यर्थं मनस्से संकल्प नगां वारयं ते ये तोन्मिन्द्रमुस्तवामेषानं वस्वस्वराज्यं न राधसामर्दिशन्नः प्रस्तो शुदवगाशि शत्स्रवत्साम गीयमानो अभिराधसा जुगरतो आनो भरदक्षिणेनाभि सव्येन प्रवृषा इन्द्रमाणो वसोर्निर्भाको उपक्रमस्वा भरदृषदा दृष्टो जनानाम् अदा सुष्टरस्सवेदः इन्द्रयमुनुतेऽस्ति वाजो विप्रेभिसरित्वः अस्माभिः सुगं सुरः सद्यो जुवस्ते वाजा अस्मभ्यो विश्वश्चन्द्राः वशैष्टमुक्षोजरन्ते गणानां त्वा गणपतिं हवामहे कविं कवीनां पूर्णं दुधाति रव्योसानेति एकदा प्रणुपहारति एकदेवे जमान आयुष्येजो दधाति ओम स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्टं राज्यं महाराजमाधिपत्यमयं मंगलं गुरुदेवाय महनीय गुणात्मने सर्वलोकशरण्याय साधुरूपाय मंगलम्। श्री वीर धर्मजमात गुरवे नमः। कर्पूर महामंगलानंद नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि। गुरवे नमः। पादारविन्दयोः महामन्त्रपुष्पाक्षरां समर्पयामि। भोलो वीर धर्मज माता की ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः कृपाकटाक्ष संपूर्ण प्राप्त्यर्थं भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः
वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्दातो स्वस्ति नो बृहस्पतिर्दधातु ఇతను కొత్త ఎమ్మెల్సీ అతను జగదేవ్ గుజరాత్ కొత్త ఎమ్మెల్సీ ఇది ముగ్గురు కొత్త ఎంపీ కొత్త ఎమ్మెల్సీ Wow.